सार विदेश वैदेशिका बसे धर्मसी प्रथम कारणम् मनश्चलशिय निकेतनम् पञ्चकं तथा भूतगण सर्वे अनात्मनीय कपीनानि जजन विषय पञ्चकं तथा भूतगण सर्वे अनात्मनीय कपीनानि जजन परत्रिम्नौ कथं जतन चेतनम् विस्मरसि आत्मोचनम् मनश्चलशिय निकेतनम् पथे मन कुरुवारोहण सत्यपथे मन कुरुवारोहण प्रेमलोकोच्चरश्चलनुक्षणम् तबतु संबलम् भवतु पुनोत्थानम् सम्भोपनम् मनश्चलशिय निकेतनम् मनश्चलशिय निकेतनम् संसार विदेश वैदेशिका वसे धर्मसि प्रथम कारणम् मनश्चलशिय निकेतनम् मनश्चलशिय निकेतनम्।